श्री गुरुचरणारविन्दाभ्यां नमः। श्रीरामचन्द्रपरब्रह्मणे ओं नमः प्रणव वेदना विद्या भगवद्या संप्रदाय कर्तृभ्यः वंशऋषिभ्यः नमो महभ्यो गुरुभ्यः नमः सर्वेभ्यः। पारिमाण्डल्य भिन्नानां कारणत्वम् उदाहृतम् इति ग्रन्थकारेण उक्तम्। पारिमाण्डल्य इत्युक्ते परमाणुरूपम् इति उक्तम्। परमाणुभिः सह परम महत् परिमाणानामपि परमाणूनां परम महत् परिमाणानाम् अतीन्द्रिय सामान्यानां विशेषाणां च कारणत्वं नास्ति इत्युक्तं। तद्भिन्नेषु तेषां तद्भिन्नेषु इत्युक्ते चतुर्षु परमाणुषु परमाणूनां परम महत् परिमाणानां अतीन्द्रिय सामान्यानां विशेषाणां च कारणत्वं नास्ति। तत्र कारणत्वम् इत्युक्तवशात् प्रसङ्गवशात् कारणत्वम् उपेक्षणीयः नास्ति, अत्यावश्यकः इति कारणत्वमपि उदाहरति ग्रन्थकारः। तत्र आत्ममानसप्रत्यक्षे आत्मपरममहत्त्वस्य कारणत्वात् महत्परिमाणं कालादेः बोध्यम् इति ग्रन्थकारेण उक्तमस्ति। आत्मनः मनोजन्यप्रत्यक्षे आत्मगतपरममहत्परिमाणस्य समवायेन कारणत्वम् आत्मनिष्ठ परममहत्परिमाणं विहाय कालादेः कालस्य विशेष्य कालादेः इत्युक्ते अकारणम् इति बोध्यम्। कालादेः इत्युक्ते आत्मपरममहत्त्वस्य कारणत्वम् अस्ति, किन्तु कालादेः कालस्य विशेष्य च अकारणं कारणं नास्ति इति बोध्यम्। तस्यापि न कारणत्वम् इत्याचार्याणाम् आशयम् इत्यन्ये उदयनाचार्यैः आत्मगतपरममहत्परिमाणस्यापि कारणता नास्ति इति ग्रन्थे उल्लिखितमस्ति। ज्ञानातिरिक्तकार्यस्य कारणत्वं नास्ति इत्येव उक्तम् इति अन्ये वदन्ति। सामान्यकार्यस्य तु कारणत्वं वर्तते। तथैव उच्यते तन्न ज्ञानातिरिक्तं प्रत्येव कारणतया आचार्यैः उत्पत्तिः। इदानीं कारणत्वं निरूपयति। अन्यथा सिद्धिशून्यस्य नेता पूर्ववृत्तिता कारणत्वं भवेत् तस्य त्रैविध्यं परिकीर्तितम् इत्युक्ते अन्यथा सिद्धिशून्यस्य अन्यथा सिद्धिभिन्नत्वे सति नियता इत्युक्ते नैतत्वे सति पूर्ववृत्तिता पूर्ववृत्तित्वं कारणत्वं भवेत् तस्य इत्युक्ते कारणत्वस्य त्रैविध्यं परिकीर्तितं त्रिविधम् अस्ति इति उक्तमस्ति। अन्यथा सिद्धिभिन्नत्वे सति नैतत्वे सति पूर्ववर्तित्वं कारणत्वम् इत्युक्ते घटादिकारणे कपाल दण्ड चत्वारः वर्तन्ते। मृत्तिका जलम् इत्यादयः वर्तन्ते। नियतत्वे सति इति उक्तत्वात् दण्डत्वादेः घटकारणत्व आपत्ति निवारणाय नियतत्वे सति दण्डत्वादेः घटकारणत्व आपत्ति निवारणाय तत्र दण्डत्वमपि यदा दण्डः अस्ति दण्डत्वमपि अस्ति दण्डरूपमपि अस्ति चक्ररूपमपि अस्ति। एतत् सर्वेषु कारणत्व आपत्ति निवारणाय अन्यथा सिद्धिशून्यत्वे सति पृथक् अन्यथा सिद्धिः इति अग्रे आगमिष्यति। तत्र पश्यामः रासबाधो अतिव्याप्तिवारणाय नियतत्वे सति इति तदा रास तत्र पूर्ववृत्तित्वे रासभावमपि वर्तते। अतः नियतत्वं तत्र व्यापकत्वम् अस्ति वा नियतत्वम् अस्ति वा इति कारणमपि तत्र दत्तम्। अतः रासभावो अतिव्याप्तिवारः भवति। अन्यथा सिद्धिशून्यतया घटत्वावच्छिन्न निरूपित व्यापकत्वात्मक नियतया घटत्वेन स्वस्य कारणत्व आपत्तिवारणाय पूर्ववृत्तित्वम् इति धारणम् अस्ति। अतः पूर्ववृत्तित्वमपि आवश्यकम् अन्यथा सिद्धित्वमपि आवश्यकम्। तथैव
नियतत्वम् अपि आवश्यकं भवति। अन्यथा सिद्धिशून्यत्वे सति अन्यथा सिद्धिभिन्नत्वे सति नियतत्वे सति पूर्ववृत्तित्वं कारणत्वम् इति ग्रन्थकारः उक्तमस्ति। समवायिकारणत्वं ज्ञेयम् अथापि असमवायिहेतुत्वम् एवं न्यायनयज्ञैः द्वितीयं नित्यं निमित्तहेतुत्वम् समवायिकारणत्वं ज्ञेयं समवायिकारणत्वं किमपि वदति अथापि तदनन्तरम् असमवायिहेतुत्वम् असमवायिकारणमपि एवं विधया न्यायनयज्ञैः न्यायपद्धति ज्ञातैः न्यायविद्वांसैः तृतीयं प्रथमं समवायिकारणत्वं तृतीयं च असमवायिहेतुत्वम् तृतीयं निमित्तहेतुत्वं निमित्तकारणमिति उक्तमस्ति। तदा न कारणत्वं किं किम् अतः अन्यथा सिद्ध्यति अत एव अन्यथा सिद्धिशून्यत्वे सति उक्तं नास्ति। तस्य कारणस्य यत् समवेतं कार्यं भवति ज्ञेयं तु समवायिजनकं तत् तत्रासन्नं जनकं द्वितीयम् आभ्यां परं तृतीयं च यत् समवेतं इत्युक्ते विष्णुः समवेतं तन्त्वादौ यदि पटः अस्ति चेत् तन्त्वादौ समवायसम्बन्धेन स्थितं सत् समवेतम् इत्युक्ते समवायसम्बन्धेन वर्तमानं सत् कार्यं पटादिकार्यं भवति उत्पद्यते तत् तत्त्वादिकं समवायिजनकं ज्ञेयं समवायिजनकं ज्ञानम् इत्युक्ते समवायिकारणं ज्ञातव्यं तन्त्वादौ समवायसम्बन्धेन स्थित्वा पटं यः जनयति तत्तु समवायिकारणम् इत्युक्ते कार्यनिष्ठ समवायसम्बन्धावच्छिन्न आदेयतानिरोधित अधिकरणत्वं समवायिकारणत्वं तदेव समवायसम्बन्धावच्छिन्न कार्यता निरूपित समवायसम्बन्धावच्छिन्न कार्यता निरूपित तादात्म्यसम्बन्धावच्छिन्न कारणत्वं समवायिकारणत्वं भवति तादात्म्यसम्बन्धावच्छिन्न पटं प्रति तन्तुः समवायिकारणं पटम् अस्ति पटं प्रति तन्तुः समवायिकारणं तन्तौ समवायिकारणेन तन्तुसंयोगः अपि अस्ति यदा पटः समवायेन तन्तौ वर्तते तन्तौ समवायेन तन्तुसंयोगः अपि वर्तते सः तन्तुसंयोगः पटस्य कारणं भवति पटजनने कारणं जनकः भवति इति असमवायिकारणं तन्तुसंयोगः इत्युक्ते पटं प्रति तन्तुः समवायिकारणं तन्तौ समवायेन स्थित्वा तन्तुसंयोगः पटं प्रति कारणं भवति इति असमवायिकारणं तत्र इति समवायिकारणे आसन्नं प्रत्यासन्नं कारणं द्वितीयम् असमवायिकारणम् इत्यर्थः प्रथमं कारणं समवायिकारणं उदाहरणं द्वितीयं कारणं तत्र इत्युक्ते पटस्य समवायिकारणे तन्त्वात्मके तद्विषये एव वदति खलु तत्र समवायिकारणे आसन्नम् अन्यत् पुस्तकेषु प्रत्यासन्नम् इत्युक्ते प्रत्यासन्नम् इत्युक्ते वर्तमानम् इत्युक्ते समवायसम्बन्धेन वर्तमानं तन्तुसंयोगम् असमवायिकारणं तद्भवति द्वितीयं कारणम् द्वितीयं कारणम् इत्युक्ते असमवायिकारणं तन्तुसंयोगः पटं प्रति असमवायिकारणं तन्तुसंयोगः असमवायिकारणं तन्तुसंयोगः तत्र पटस्य समवायिकारणे पञ्चात्मके समवायेन स्थित्वा पटं जनयति अतः असमवायिकारणम् इति द्वितीयं तत्र किञ्चित् वैलक्षण्यं भवति अत्र यद्यपि तुरीतन्तुसंयोगानां पटसमवायिकारणं स्यात् अत्र यद्यपि तन्तुसंयोगः असमवायिकारणत्वेन कारणं भूत्वा पटं जनयति इति उक्तम् अत्र यद्यपि एवं सत्यपि तुरीतन्तुसंयोगः वर्तते खलु तत् पट असमवायिकारणं स्यात् पटस्य असमवायिकारणं तुरीतन्तुसंयोगः अपि भवितुम् अर्हति कथम् इति चेत् पटः तन्तौ समवायेन वर्तते
तन्तुः तन्तसमवायेन वर्तते, तन्तौ तन्तुसंयोगः समवायेन वर्तते, समवायेन तन्तौ स्थित्वा पटं जनयति इति कारणात् तन्तुसंयोगः समवायकारणम् इति अस्माभिः चिन्तितमासीत्। तथैव तन्तौ केवलं तन्तुसंयोगः एव नास्ति, तुरीतन्तुसंयोगः अपि अस्ति। तदपि तुरीतन्तुसंयोगः अपि तन्तौ एव वर्तते, समवायेनैव वर्तते। तुरीतन्तुसंयोगः अपि पटं प्रति कारणं भवति, पटजननम् इति कारणं भवति। अतः तुरीतन्तुसंयोगः अपि असमवायिकारणं भवितुम् अर्हति खलु इति संशयः तत्र। तत्र पटस्य तन्तुः समवायिकारणं, तन्तौ समवायेन स्थित्वा तन्तुसंयोगः पटं जनयति, अतः असमवायिकारणं भवति। तदेव तुरीतन्तुसंयोगः अपि तन्तौ समवायेन स्थित्वा पटं प्रति कारणं भवति इति कारणात् तुरीतन्तुसंयोगे असमवायिकारणं स्यात् इति संशयः तत्र भवेत् इति उक्तम्। तदैव द्वितीयम् उदाहरणं प्रस्तौते। एवं वेदादीनाम् अभिघाताद्यसमवायिकारणं स्यात्। एवमेव अभिघातः इत्युक्ते हस्तयोः संयोगः यः शब्दजनकः वेगेन शब्दजनकः संयोगः प्रतिघातम् अभिघातम् उच्यते। अभिघातः कुत्र हस्ते समवाये वर्तते, हस्ते हस्तसंयोगः अपि वर्तते समवाये, हस्तसंयोगः अभिघातं जनयति इति कारणात् हस्तसंयोगः असमवायिकारणं भवति। तद्वदेव हस्ते वेगः अपि अस्ति, वेगः अपि समवायेनैव हस्ते वर्तते वेगः अपि अभिघातं जनयति। यदि वेगः न स्यात् तत्र शब्दं न भवति। अतः वेगः अपि हस्ते समवायेन स्थित्वा अभिघातं जनयति इति कारणात् वेगोऽपि असमवायिकारणः स्यात् इति द्वितीयस्थानम् उदाहरणं दर्शयति। तृतीयम् उदाहरणम् एवं दर्शयति। एवं ज्ञानादीनाम् अपि इच्छादि असमवायिकारणं स्यात्। इच्छादौ ज्ञानादीनामपि असमवायिकारणम् एवं भवेत्। कथम् इत्युक्ते इच्छा आत्मनि वर्तते, इच्छा आत्मसंयोगसम्बन्धः वर्तते। आत्मनि इच्छा, कृतिः, प्रयत्नः, द्वेषः, संस्कारः, धर्मः, अधर्मः इत्यादयः वर्तन्ते। आत्मनि इच्छासमवायसम्बन्धेन वर्तते। तदेव आत्मनि आत्मनःसंयोगः समवायसम्बन्धेन वर्तते। समवायसम्बन्धेन वर्तमानं सत् इच्छां जनयति आत्मनःसंयोगः इति असमवायिकारणं भवति। तद्वदेव आत्मनि ज्ञानमपि समवायेन वर्तते। तज्ज्ञानमपि इच्छायाः कारणं भवति। यदि ज्ञानं स्यात् तदेव इच्छा स्यात्। तद्विषये ज्ञानमेव न स्यात् अस्माकम् इच्छा नैव भवति। अतः ज्ञानमपि इच्छाजनकं भवति, इच्छायाः कारणं भवति। ज्ञानमपि समवायसम्बन्धेन आत्मनि वर्तते, अतः ज्ञानमपि असमवायिकारणं स्यात्। इच्छायाः समवायिकारणम् आत्मा भवति, इच्छायाः असमवायिकारणम् आत्मनःसंयोगः भवति। ज्ञानमपि आत्मनि समवायेन स्थित्वा इच्छां जनयति इति कारणात् असमवायिकारणं स्यात्। तत्र त्रिविधस्थलेषु तत्र असमवायिकारणं कथं भवति इति दर्शितं। शङ्कामपि तत्र दर्शयति। तत्रापि एवं हानिः स्यात् इति। तथापि पट असमवायिकारणलक्षणं तुरीतन्तुसंयोगभिन्नत्वं देयम्। एवं स्थिते अपि पटस्य असमवायिकारणलक्षणं, पटस्य असमवायिकारणलक्षणे किं वक्तव्यं? तुरीतन्तुसंयोगभिन्नत्वम् इति देयम्। तदा प्रथमस्थले असमवायिकारणलक्षणं किं भवति? तुरीतन्तुसंयोगभिन्नत्वे सति पटसमवायिकारणवृत्तित्वे सति कारणत्वम् असमवायिकारणम्। द्वितीयस्थले असमवायिकारणस्य लक्षणं किं भवति? वेगभिन्नत्वे सति समवायिकारणवृत्तित्वे सति कारणत्वं भवति असमवायिकारणम्। तथैव उच्यते तत्तत् कार्य समवायिकारणलक्षणे तत्तद् भिन्नत्वं देयम् इति ग्रन्थकारैः उच्यते।
किन्तु तृतीयं लक्षणम् अस्ति खलु आत्मनि, तत्र किं वदति ग्रन्थकारः, आत्मविशेषगुणानां तु कुत्रापि असमवायिकारणं नास्ति, तेन तद्भिन्नत्वं सामान्यलक्षणे ध्येयमेव। तत्र तु समवायिकारणम् असमवायिकारणं दर्शितं नास्ति प्रथमस्थले तृतीयस्थले, किन्तु तृतीयस्थले आत्मविषये आत्ममनसंयोगविषये तत्र आत्मविशेषगुणानां तु, आत्मनि विशेषगुणाः इत्युक्ते किं, ज्ञानम्, इच्छा, कृतिः, प्रयत्नः, धर्मः, अधर्मः, संस्कारः इत्यादि प्रयत्नः, एतत् सर्वं वर्तते खलु। आत्मविशेषगुणानां तु कुत्रापि असमवायिकारणत्वं नास्ति, असमवायिकारणत्वमेव तेषां न वर्तते इति उक्तं। तेन तत्कारणवशात् तद्भिन्नत्वं सामान्यलक्षणे देयते। उपरि द्वयोः स्थले विशेषलक्षणे यदा पट तन्तु तुरीतन्तु संयोगे एव विशेषलक्षणे जाते एव यदा अतिव्याप्तिः भवति इति कारणात् तत्र तुरीतन्तु संयोगभिन्नत्वे सति उक्तं। तथैव अभिघाते वेगः अपि असमवायिकारणत्वेन अतिव्याप्तं भवति इति कारणात् तत्र किम् उक्तं, तत्रापि अस्माकं द्वितीयस्तरे वेदभिन्नत्वे सति अस्माकं देयं वर्तते लक्ष्यं, किन्तु अत्र आत्मविशेषगुणानाम् असमवायिकारणत्वमेव नास्ति इति उक्तत्वात् तत्र सामान्यलक्षणे वा विशेषेण किञ्चित् वक्तव्यं नास्ति, सामान्यलक्षणे एव देयं भवति। कथम्, आत्मनः ये विशेषगुणाः ज्ञानम्, इच्छा, कृतिः, द्वेषः, धर्मः, अधर्मः, संस्कारः, एते पदार्थाः, पदार्थे नास्ति पदार्था, एते पदार्थाः कुत्रापि असमवायिकारणानि भवन्ति, असमवायिकारणं कदापि न भवन्ति एते गुणाः, एते पदार्थाः। अतः असमवायिकारणस्य सामान्यलक्षणे तद्भिन्नत्वम् आत्मविशेषगुणभिन्नत्वम् इति देयं भवति। तथा च लक्षणं कथं भवति, आत्मविशेषगुणभिन्नत्वे सति समवायसम्बन्धे वर्तमानं सत्कारणम् असमवायिकारणं वक्तव्यमस्ति। धन्यवादः। नमः सर्वेभ्यः।